श्रीराम अष्टोत्तरशतनाम स्तोत्रम्। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकीवल्लभो जैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः। बाली प्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमद् आश्रितः। कौशलेयः खरध्वंसी विराधवधपण्डितः विभीषणः परित्राता हरकोदण्डखण्डनः। सप्ततालप्रभेत्ता च दशग्रीवाशिरोहरः जामदग्नमहादर्प दलनस्ताण्टकान्तकः। वेदान्तसारो वेदात्मा भवरोगस्य भेषजं दूषणत्रिशिरोहन्ता त्रिमूर्तित्रिगुणात्मकः। त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः। अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः। ऋक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्त्रत्राणवरदः सुमित्रापुत्रसेवितः। सर्वदेवादिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः। सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगी महोदारः सुग्रीवेप्सितराज्यदः। सर्वपुण्याधिकफलः संस्मृतः सर्वागनाशनः। आदिपुरुषः परं पुरुषो महापुरुष एव च पुण्योदयो दयासारः पुराणपुरुषोत्तमः। स्मृत्वक्रोमिताभाषी पूर्वभाषी च राघवः। अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः। सेतुकृज्जितवारासि सर्वतीर्थमयो हरिः श्यामाङ्गः सुन्दरः शूरः पीतवासा धनुर्धरः। सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः शिवलिङ्गप्रतिष्ठाता सर्वावगुणवर्जितः। परमात्मा परं ब्रह्म सच्चिदानन्दविग्रह परं ज्योतिः परं धाम पराकाशः परात्परः। परेशः पारगः पार सर्वदेवात्मकः पर। एवं श्रीरामचन्द्रस्य नाम्ना अष्टोत्तरं शतम्। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकीवल्लभो जैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः। बाली प्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमद् आश्रितः। कौशलेयः खरध्वंसी विराधवधपण्डितः विभीषणः परित्राता हरकोदण्डखण्डनः। सप्ततालप्रभेत्ता च दशग्रीवाशिरोहरः जामदग्नमहादर्प दलनस्ताण्टकान्तकः। वेदान्तसारो वेदात्मा भवरोगस्य भेषजं दूषणत्रिशिरोहन्ता। त्रिमूर्तित्रिगुणात्मकः। त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः। त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः। अहल्याशापशमनः पितृभक्तो वरप्रदः। जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः। ऋक्षवानरसङ्घाती चित्रकूटसमाश्रयः। जयन्त्रत्राणवरदः सुमित्रापुत्रसेवितः। सर्वदेवादिदेवश्च मृतवानरजीवनः। मायामारीचहन्ता च महादेवो महाभुजः। सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः। महायोगी महोदारः सुग्रीवेप्सितराज्यदः। सर्वपुण्याधिकफलः संस्मृतः सर्वागनाशनः। आदिपुरुषः परं पुरुषो महापुरुष एव च। पुण्योदयो दयासारः पुराणपुरुषोत्तमः। स्मृत्वक्रोमिताभासी पूर्वभासी च राघवः। अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः। मायामानुषचारित्रो महादेवादिपूजितः। सेतुकृज्जितवारासी सर्वतीर्थमयो हरिः। श्यामाङ्गः सुन्दरः शूरः पीतवासा धनुर्धरः। सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः। शिवलिङ्गप्रतिष्ठाता सर्वावगुणवर्जितः। परमात्मा परं ब्रह्म सच्चिदानन्दविग्रह। परं ज्योतिः परं धाम पराकाशः परात्परः। परेशः पारगः पार सर्वदेवात्मकः पर। एवं श्रीरामचन्द्रस्य नाम्ना अष्टोत्तरं शतम्। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः। राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकीवल्लभो जैत्रो जितामित्रो जनार्दनः। विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः। बाली प्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः। सत्यव्रतो व्रतधरः सदा हनुमद् आश्रितः। कौशलेयः खरध्वंसी विराधवधपण्डितः। विभीषणः परित्राता हरकोदण्डखण्डनः। सप्ततालप्रभेत्ता च दशग्रीवाशिरोहरः। जामदग्नमहादर्प दलनस्ताण्टकान्तकः। वेदान्तसारो वेदात्मा भवरोगस्य भेषजम्। दूषणत्रिशिरोहन्ता त्रिमूर्तित्रिगुणात्मकः। त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः। त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः। अहल्याशापशमनः पितृभक्तो वरप्रदः। जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः। ऋक्षवानरसङ्घाती चित्रकूटसमाश्रयः। जयन्त्रत्राणवरदः सुमित्रापुत्रसेवितः। सर्वदेवादिदेवश्च मृतवानरजीवनः। मायामारीचहन्ता च महादेवो महाभुजः। सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः। महायोगी महोदारः सुग्रीवेप्सितराज्यदः। सर्वपुण्याधिकफलः संस्मृतः सर्वागनाशनः। आदिपुरुषः परं पुरुषो महापुरुष एव च। पुण्योदयो दयासारः पुराणपुरुषोत्तमः। स्मृत्वक्रोमिताभाषी पूर्वभासी च राघवः। अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः। मायामानुषचारित्रो महादेवादिपूजितः। सेतुकृज्जितवारासि सर्वतीर्थमयो हरिः। श्यामाङ्गः सुन्दरः शूरः पीतवासा धनुर्धरः। सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः। शिवलिङ्गप्रतिष्ठाता सर्वावगुणवर्जितः। परमात्मा परं ब्रह्म सच्चिदानन्दविग्रह। परं ज्योतिः परं धाम पराकाशः परात्परः। परेशः पारगः पार सर्वदेवात्मकः पर। एवं श्रीरामचन्द्रस्य नाम्ना अष्टोत्तरं शतम्। इति श्रीरामाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।